इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना योगदिवसावसरे उक्तं यत् अद्य योगः विश्वस्य विभिन्नेषु भागेषु वर्धमानस्य मनस्सन्तापस्य, अशान्तेः, अस्थिरतायाः च मध्ये शान्तेः मार्गं प्रददाति। नागरिक विमाननपत्तन महानिदेशालयः एयर इंडिया इति संस्थायै निर्देशं दत्तवान् यत् गभीरतया नियमोल्लङ्घनमुद्दिश्य 3 अधिकारिणः तत्क्षणमेव प्रभावेण निष्कासयन्त्विति। क्षेत्रीय ऐक्यस्य महत्वपूर्णेन भावेन ईरान देशे विलम्बितान् नेपाल श्रीलंका देशयोः नागरिकान् प्रत्यावर्तने ऑपरेशन सिन्धु इत्यस्यान्तर्गतं समावेशयितुं भारतं स्वस्य निर्वासनप्रयासान् प्रावर्तयत्। इस्राएल ईरान देशयोर् द्वन्द्वस्य 9मे दिनेपि प्रक्षेपास्त्राणां प्रहारः प्रचलति। क्यूब नगरस्य एकस्मिन् आवाससमूहे कृताक्रमणे ईरान देशस्य एकः वरिष्ठः सेनापतिः सईद इजादी मृतः। अपि च तेंदुलकर एंडरसन ट्रॉफीति निकषस्पर्धायाः पञ्चक्रीडाशृङ्खलायां द्वितीयदिवसे जलपानावकाशं यावत् भारतेन 6 क्रीडकाणां हानौ 54 धावनाङ्काः रचिताः। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् अद्य योगः विश्वस्य विभिन्नेषु भागेषु वर्धमानस्य मनस्सन्तापस्य, अशान्तेः, अस्थिरतायाः च मध्ये शान्तेः मार्गं प्रददाति तथा च शान्तियुतं, सन्तुलितं, सुस्थिरं च विश्वं प्रवर्तयितुं सामूहिकप्रयासस्य आह्वानं करोति। सः अवदत् यत् योगः विश्वं संघर्षात् सहकारं प्रति नयेदिति। आन्ध्रप्रदेशस्य विशाखापट्टनम नगरस्य रमणीय समुद्रतटं निकषा 11 अन्ताराष्ट्रिय योग दिवसोत्सवं सम्बोधयन् प्रधानमन्त्री अवदत् यत् योगः एकः विरामचिह्नः अस्ति, यतोहि मानवजातीनां श्वासयोः सन्तुलनं कर्तुं पुनः स्वस्थं भवितुं च आवश्यकं भवति। आज 11 साल बाद हम देख रहे हैं कि योग दुनिया भर में करोड़ों लोगों की जीवन शैली का हिस्सा बन चुका है। मुझे गर्व होता है जब मैं देखता हूं कि हमारे दिव्यांग साथी ब्रेल में योग शास्त्र पढ़ते हैं, वैज्ञानिक अंतरिक्ष में योग करते हैं, गांव-गांव में युवा साथी योग ओलंपियाड में भाग लेते हैं। प्रधानमन्त्री अवदत् यत् अस्मिन् वर्षे दिवसस्यास्य विषयवस्तुः योगा फॉर वन अर्थ वन हेल्थ इति अस्ति। सः अवदत् यत् जगति योगस्य प्रसाराय भारतम् आधुनिकशोधमाध्यमेन योगविज्ञानम् इतोपि सुदृढं करोति, यस्मिन् देशस्य प्रमुखाः चिकित्सासंस्थाः योगविषयिकसंशोधने निरताः सन्ति। दिल्ली के एम्स ने भी बहुत अच्छा काम करके दिखाया है। एम्स की रिसर्च में सामने आया है कि योग की कार्डियक और न्यूरोलॉजी डिसऑर्डर्स के उपचार और विमेन हेल्थ और मेंटल वेलबीइंग में अहम भूमिका है। साथियों, नेशनल आयुष मिशन के जरिए भी योग और वेलनेस के मंत्र को आगे बढ़ाया जा रहा है। अन्ताराष्ट्रिय योग दिवसः सम्पूर्णे देशे सोत्साहं समाचर्यते। अद्य देहरादून नगरस्य पुलिस लाइन इति क्षेत्रे आयोजिते योगशिबिरे राष्ट्रपतिः द्रौपदी मुर्मुः भागम् अगृह्णात्। विश्वमञ्चे योगस्य प्रोत्साहने भारतस्य महत्वपूर्णां भूमिकां प्रकाशयन्ती सा अवदत् यत् अधुना विश्वसमुदायः योगस्य विषये अधिकम् आदरं धारयति, येन महाद्वीपेषु जनाः तस्य लाभमपि अनुभवन्ति। योग पूरी मानवता की साझा धरोहर बन चुका है। ये भारत की सॉफ्ट पावर का एक अत्यंत महत्वपूर्ण उदाहरण है। भारत की पहल पर योग के प्रति विश्व समुदाय का सम्मान बढ़ा है और दुनिया भर के लोग इससे लाभान्वित हो रहे हैं।
संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः www.newsonair.gov.in वेबसाइट इत्यत्र अथ न्यूज ऑन एआईआर मोबाइल ऐप इत्यत्र अपि उपलब्धो भविष्यति। लद्दाख नगरे कारगिल क्षेत्रस्य क्री सुल्तान चू क्रीडाङ्गणे अन्ताराष्ट्रिय योग दिवसः अत्यन्तोत्साहेन आचर्यत। गोवा राज्ये मुख्यमंत्री डॉ प्रमोद सावन्तः तालीगांव नगरस्य श्यामप्रसाद मुखर्जी क्रीडाङ्गणे योग दिवसस्य कार्यक्रमस्य नेतृत्वं कृतवान्। सः योगः विश्वस्य कृते भारतस्य महान् उपहारः इति च उद्घोषितवान्। गोवा राज्ये 11 अन्ताराष्ट्रिय योग दिवसः वैभवेन आध्यात्मिकशक्त्या च आचर्यते। केन्द्रीय नवीन पुनर्नवीकरणीय ऊर्जा राज्यमन्त्री श्रीपाद नायकः ओल्ड गोवा नगरस्य भव्य चर्च कॉन्वेंट इति विश्वविदितस्थले उत्सवस्यास्य नेतृत्वं कृतवान्। सभां सम्बोधयन् सः कथं योगः न केवलं शरीरम् अपितु मनसः आत्मनश्च पोषणं करोतीति उक्तवान्। राष्ट्रिय राजधान्याम् आकाशवाणी मुख्यालयेपि विशेष योग सत्रस्य आयोजनम् अभवत्। आकाशवाण्याः महानिदेशिका डॉ प्रज्ञा पालिवाल गौड अनया साकम् अतिरिक्त महानिदेशकः एल मधु नागश्च अधिकारिभिः कर्मचारिभिश्च समं कार्यक्रमेऽस्मिन् भागं गृहीत्वा योगासनानाम् अभ्यासम् अकुरुताम्। रियाद देशस्य भारतीय दूतावासेन अन्ताराष्ट्रिय योग दिवसः सोल्लासं समाचरितः। अनेनैव प्रकारेण विभिन्न देशस्थैः भारतीय दूतावासैरपि दिवसस्यास्य समायोजनं जनान् संयोज्य उत्साहपूर्वकं समाचरितम्। नागरिक विमानपत्तन महानिदेशालयः एयर इंडिया इति संस्थायै निर्देशं दत्तवान् यत् गभीरतया नियमोल्लङ्घनमुद्दिश्य 3 अधिकारिणः तत्क्षणप्रभावेण निष्कासयन्त्विति। आन्तरिक अनुशासनात्मक कार्याचरणाय च निर्देशं दत्तवान्। सहैव हि परिणामानां प्रस्तुतिः 10 दिनेषु निवेदयन्त्विति निर्देशं दत्तवान्। एकस्मिन् वक्तव्ये DGCA इत्यनेन उक्तं यत् एते अधिकारिणः परिचालनदोषाणां कृते उत्तरदायिनः सन्ति इति। क्षेत्रीय ऐक्यस्य महत्वपूर्णेन भावेन ईरान देशे विलम्बितान् नेपाल श्रीलंका देशयोः नागरिकान् प्रत्यावर्तने समावेशयितुम् ऑपरेशन सिन्धु इत्यस्यान्तर्गतं भारतं स्वस्य निर्वासनप्रयासान् प्रावर्तयत्। एक्स इत्यत्र प्रदत्ते सन्देशे उक्तमस्ति यत् नेपाल श्रीलंका सर्वकारयोः औपचारिक अनुरोधानुगुणम् एतत् कार्यम् अभवदिति। इस्राएल ईरान देशयोर्द्वन्द्वस्य 9मे दिनेपि प्रक्षेपास्त्राणां प्रहारः प्रचलति। गतरात्रौ एव इस्राएल देशेन ईरान देशस्य परमाणु संरचनां विरुध्य सैन्यकार्याचरणं कृतम्। इस्राएल सैन्यप्रवक्त्रा उक्तं यत् मध्य ईरान देशे क्षेपणास्त्रभण्डारस्य आधारभूत संरचनास्थलानि विरुध्य आक्रमणानां श्रृङ्खला समारब्धास्ति। इस्राएलस्य रक्षामन्त्रिणा इस्राएल काज़ इत्यनेन उक्तं यत् क्यूम नगरस्य एकस्मिन् आवाससमूहे कृताक्रमणे ईरान देशस्य एकः वरिष्ठः सेनापतिः सईद ईजादी मृतः। अद्य प्रातःकाले इम्फाहान नगरस्य परमाणुकेन्द्रे इस्राएल देशपक्षतः आक्रमणस्य सूचना अपि ईरानी सञ्चारमाध्यमेन प्रदत्तास्ति। ईरानस्य वायुरक्षया च अस्याक्रमणस्य प्रतिक्रिया प्रदत्ता इत्यपि उच्यते। आर्थिकवर्षेऽस्मिन् देशस्य सकलप्रत्यक्षकरसंग्रहः 0.86% वृद्धिं प्राप्य जूनमासस्य 29 दिनाङ्कपर्यन्तं प्रायः 5.5 लक्षकोटिरूप्यकाणि अभवत्। गतवर्षस्य च समानकाले प्रायः 5.5 लक्षरूप्यकाणि एव आसीत्। क्रिकेट क्रीडायां भारत इंग्लैंड देशयोः मध्ये तेन्दुलकर एंडरसन ट्रॉफी इति निकषस्पर्धायाः पञ्चक्रीडा श्रृङ्खलायाः प्रथमक्रीडा लीड्स नगरस्य हेडिंग्ले क्रीडाङ्गणे प्रचलति, यत्र द्वितीयदिवसस्य जलपानावकाशं यावत् भारतेन 6 क्रीडकाणां हानौ 54 धावनाङ्काः रचिताः। इति वार्ताः।